ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। वयम् अद्य तत्पुरुषप्रकरणे अग्रिमं सूत्रं पठामः। ततः पूर्वं प्राक्तनपाठे अस्माभिः यद्यत् पठितं तत्सकृत् स्मरामः। प्राक्तनपाठे अस्माभिः रात्रान्हाः पुंसि इति सूत्रं, तस्य च सूत्रस्य अहोरात्रः, पूर्वाह्नः, द्यः इत्यादीनि उदाहरणानि पठितानि। तदनन्तरं लिङ्गानुशासनस्य एकं सूत्रं पठितं, संख्यापूर्वं रात्रं क्लीबम् इति। ततः परम् अपथन्नपुंसकम् इति अपथम् इति शब्दस्य समासान्तस्य नपुंसकसंज्ञाविधायकं सूत्रं पठितं। ततः परम् अर्धर्चाः पुंसि च इति सूत्रं पठितम्। अर्धर्चादिगणे पठिताः शब्दाः ये सन्ति ते शब्दाः नपुंसकलिङ्गे अपि भवन्ति, पुल्लिङ्गे अपि भवन्ति इति पठितं। तस्य गणस्य पाठः अपि कृतः। ततः परं जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् इति सूत्रं पठितं। तस्य उदाहरणानि दृष्टानि। बहुवचन विधायकम् इदं सूत्रं जात्याख्यायां गम्यमानायां जातिवाचकः शब्दश्चेत् सः एकत्वेऽपि प्रयुज्यते, विकल्पेन बहुत्वेऽपि प्रयुज्यते इत्यर्थः। इदानीं तदेव वचन विधायकं यद्भवति, बहुवचन विधायकम् अग्रिमं सूत्रम् अस्माभिः पठिष्यते। तत्र अग्रिमं सूत्रं भवति अस्मदो द्वयोश्च इति। साक्षात् अग्रिममेव सूत्रम् अस्ति। जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् इति सूत्रात् अग्रिममेव सूत्रम् अष्टाध्याय्याम् इदं भवति। तत्र अस्मदः इति यद्वर्तते तत् षष्ठी विभक्तेः एकवचनम् अस्ति। द्वयोश्च, द्वयोः इति सप्तमी विभक्तेः द्विवचनम् अस्ति। च इति अव्ययपदं भवति। तत्र गतसूत्रात् एकस्मिन् बहुवचनम् अन्यतरस्याम् इति अनुवर्तते। कथयति व्याख्याता, प्रवेशयति सविशेषणस्य। सः तु अग्रिमम् एव तत्र विचार, नाम व्याख्यात्रा तत्र सूत्रार्थः अथवा उदाहरणादिविचारः न क्रियमाणः वर्तते। कुतः? तत्र तथा विशेषः न लक्षितः तेन अतः। अस्तु, तर्हि सः साक्षात् वार्तिकविषये एव चर्चां कुर्वन्नस्ति। वयं तु तावत् सूत्रस्य अर्थम् उदाहरणमपि द्रक्ष्यामः। भवतु, तर्हि सूत्रस्य अर्थः कः इति चेत् कथयति, एकत्वे द्वित्वे च विवक्षिते अस्मद् शब्दः यः वर्तते, अस्मदः बहुवचनं वा स्यात् इति। एकत्वे द्वित्वे च विवक्षिते, नाम एकत्वे एकत्वं यदा विवक्षितं भवति, अपि च द्वित्वं च यदा विवक्षितं भवति, तदा अस्मत् शब्दस्य बहुवचनं विकल्पेन भवति इति। तत्र एकस्मिन् इति गतसूत्रात् आयातं खलु, तस्मात् एकत्वे इति अर्थः लभ्यते। सूत्रे विद्यमानेन द्वयोः इत्यनेन द्वित्वार्थः लभ्यते इति। एवमस्ति खलु।
तत्र उदाहरणम् अस्ति। उदाहृतं वयं ब्रूमः इति। वयम् इत्यत्र अस्मत् शब्दः भवति इति वयं जानीमः एव। तत्र बहुवचनत्वम् एतेन क्रियते। कदा? एकत्वे विवक्षिते, द्वित्वे च विवक्षिते इति। नाम विवक्षा अस्ति अहं ब्रवीमि इति। नाम अहमिति अस्मत् शब्दस्य एकवचनस्य विवक्षा अस्ति। तर्हि तत्र एकवचनस्थाने बहुवचनं प्रयोक्तुं शक्नुमः। नाम वयं ब्रूमः इति वक्तुं शक्नुमः इति। पक्षे यत्र एकत्वस्य विवक्षा अस्ति तत्र अहं ब्रवीमि इत्येव भविष्यति। यत्र च द्वित्वस्य विवक्षा वर्तते तत्र आवां ब्रूवः इत्येव भविष्यति। नाम आवां ब्रूवः इति द्वित्वविवक्षायां बहुवचनस्य प्रयोगः भवितुम् अर्हति। वयं ब्रूमः इति। अथवा अहं ब्रवीमि इत्यत्रापि बहुवचनस्य प्रयोगः भवितुम् अर्हति। नाम अहम् एकः एव यदि वदन्नस्मि तर्हि ब्रुवन्नस्मि तर्हि अहं तत्र बहुवचनस्य प्रयोगं कृत्वा आत्मनः कृते वक्तुं शक्नोमि आवां वयं ब्रूमः इति। विवक्षा एकवचनस्य एव अस्ति, परन्तु एकवचनस्य तत्र द्वित्वं बहुवचनत्वम् एतेन सूत्रेण विधीयते। एवमेव मया सह अन्यः अपि कश्चन अस्ति, आवाभ्यां वक्तव्यम् अस्ति, तदा आवां ब्रूवः इत्यपि वदामः, परन्तु तत्र बहुवचनत्वमपि वयं प्रयोक्तुं शक्नुमः। वदन्तौ आवां द्वौ एव स्वः, परन्तु बहुवचनस्यापि तत्र प्रयोगः भवितुम् अर्हति। अतः आवां ब्रूवः इति वयं तत्र प्रयोगं कुर्मः इति उदाहरणं भवति सूत्रस्यास्य। ततः अत्र किञ्चन वार्तिकं पठ्यते। वार्तिकम् एवं भवति। किं? सविशेषणस्य प्रतिषेधः इति। नाम अस्मच्छब्दः विशेषणपूर्वकः यदि वाक्ये उपयुज्यते, कस्य विशेषणपूर्वकः? नाम अस्मच्छब्दस्य यदि किमपि विशेषणम् उपयुज्यते, सविशेषणस्य विशेषेण सहितस्य, कस्य? अस्मदः, तत्र अन्वयः वर्तते। वार्तिके अस्मदः इत्यस्य अनुवर्तनं भवति। नाम सविशेषणस्य अस्मदः प्रतिषेधः वक्तव्यः इति। कस्य प्रतिषेधः? बहुवचनत्वस्य प्रतिषेधः वक्तव्यः। उदाहरणमस्ति, पटुरहं ब्रवीमि। तर्हि अत्र वाक्ये विशेषणम् अस्ति। किं? पटुः। विशेष्यपदं किम्? अहम्। अहं कीदृशः? अहं पटुः इति। तर्हि अत्र इदानीम् अस्मच्छब्दः सविशेषणसम्पन्नः, नाम विशेषेण सहितः वर्तते। विशेषणपदं तत्र पटुः इति अस्ति। अतः यदा तु वाक्ये अस्मच्छब्दस्य किमपि विशेषणम् उपात्तं भवति तदा अस्मदो द्वयोश्च इति विधिः न प्रवर्तते इत्यर्थः। अत्र वयं पटु आवां ब्रूवः इति वक्तुं न शक्नुमः। क्षन्तव्यः, बहुवचनस्य प्रयोगः कर्तुं न शक्यते। यथा पटवः वयं ब्रूमः इति वक्तुं न शक्नुमः। यदा विशेषणरहितः केवल अस्मच्छब्दः उपयुज्यते तदा एव तत्र द्वित्वम् अपि प्रयोक्तुं शक्यते, बहुत्वम् अपि प्रयोक्तुं शक्यते, एकत्वं तु प्रयुज्यते एव। इदं स्वारस्यम् अस्य वार्तिकस्य भवति। तर्हि इदमपि अस्मिन् सूत्रे एतावान् विशेषः वार्तिकसहितः वर्तते। सः सर्वोऽपि विचारः कृतः। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अस्मिन्नेव क्रमे जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् अस्मदो द्वयोश्च, ततः साक्षात् अग्रिममेव सूत्रं भवति।
अस्तु, अग्रिमसूत्रात् पूर्वं व्याख्यात्रा किमपि उच्यमानम् अस्ति, तदपि पश्यामः। पश्चात् अग्रिमं सूत्रम् आरभामहे। किमुक्तम्? त्वं राजा वयमपि उपासित गुरुप्रज्ञाभिमानोन्नताः इति कश्चन प्रयोगः। त्वं राजा वयमपि उपासित गुरुप्रज्ञाभिमानोन्नताः इत्यत्र तु अवयवगत बहुत्वाभिप्रायं बहुवचनम् इति अस्ति। प्रकृते अवयवगत बहुत्वाभिप्रायं बहुवचनं वर्तते। इदानीं प्रकृते नाम कस्यचित् काव्यस्य इदम् उदाहरणं वर्तते। तत्रापि कश्चन एकः एव जनः इदं वदन् अस्ति। तत्र च वयम् इत्यस्य अस्मच्छब्दस्य विशेषणपदम् उपात्तं वर्तते। अस्मच्छब्दस्य विशेषणपदं किम् अस्ति? उपासित गुरुप्रज्ञाभिमानोन्नताः इति अस्ति। परन्तु तत्र काव्यस्य प्रसङ्गं दृष्ट्वा ज्ञातुं शक्यते। प्रायः अत्र इदं यत् कथयन् अस्ति सः कश्चन जनः एकः एव अस्ति। एकस्य जनस्य एव इदं वचनम् अस्ति, न तु द्वयोः न च बहूनाम्। अतः प्रकृते अस्मच्छब्दस्य विशेषणपदम् अस्ति खलु किम्? उपासित गुरुप्रज्ञाभिमानोन्नतः इति। तथापि विशेषणे सत्यपि अत्र बहुवचनं श्रूयते खलु। नाम विशेषणे सत्यपि अत्र वयम् उपासित गुरुप्रज्ञाभिमानोन्नताः इति कथं तत्र बहुवचनत्वम् इति चेत् तत्र कथ्यते इत्यत्र तु अवयवगत बहुत्वाभिप्रायं बहुवचनम्। नाम अवयवगत बहुत्वाभिप्रायं नाम प्रकृते एकः न स्यात्, बहवः एव स्युः। नाम एतद्वचनस्य कथयिता कश्चन एकः नास्ति, बहवः सन्ति, बहवः अवयवरूपाः तत्र वर्तन्ते इति पंक्तेः अभिप्रायः। विशिष्य तु अत्रत्य अस्याः पंक्तेः स्वारस्यं यस्मिन् काव्ये इदं वाक्यं पठितम्, एषा पंक्तिः वर्तते, तद्वाक्यस्य तत्र पौर्वापर्यं दृष्ट्वा तत्र एतस्य कथनस्य वाक्यस्य यः वक्ता वर्तते सः कश्चन एकः एव वा बहवः वा इति तत्र द्रष्टव्यम्। यद्यपि एकः एव कश्चन स्यात् वाक्यस्य प्रयोक्ता, परन्तु तत्र बहूनां पक्षात् सः इदं वाक्यं वदन् अस्ति। अतः सविशेषणस्य तत्र नाम तत्र बहुत्वं प्रयुक्तं दृश्यते इत्यर्थः। नाम बहवः एव तत्र जनाः वर्तन्ते, एकः अथवा द्वौ जनौ तत्र न स्तः इति किमपि तत्र प्रसङ्गानुरोधेन अस्माभिः समन्वयनं कर्तव्यं स्यात्। सद्यः कस्मिन् काव्ये इदं पठितम् अस्ति इति तु द्रष्टव्यम् अस्ति। सः विषयः न मे उपस्थितः, परन्तु सूत्रगतः तु विचारः अस्माभिः कृत एव। अस्तु, अयं सूत्रातिरिक्तः विचारः, सूत्रसम्बद्धविचारस्तु अस्ति। सूत्रेण असम्बद्धविचारः अस्ति इति तु न वक्तुं शक्यते, परन्तु सूत्रसम्बद्धविचारस्तु नितराम् अस्ति एव। सकृद टीकान्तरे एतद्वाक्यमादाय कश्चन विचारः प्रवृत्तः अस्ति वा इति एकवारं पश्यामि। नैव न दृश्यते। अस्तु, भवतु तर्हि अत्र यावान् विचारः कर्तव्यः आसीत् सः कृत एव। इदानीम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं वर्तते फल्गुनी प्रोष्ठपदानां च नक्षत्रे इति। तत्र पदच्छेदः ज्ञातव्यः आदौ। फल्गुनी प्रोष्ठपदाभ्याम् इति तत्र षष्ठी विभक्तिः भवति, बहुवचनं च भवति। च इति अव्ययपदं भवति। नक्षत्रे इति सप्तमी विभक्तेः एकवचनं भवति। तत्र नक्षत्रे सप्तमी विभक्तेः एकवचनं नास्ति। तत्र प्रथमा द्विवचनम् अस्ति। नक्षत्रे इति प्रथमा द्विवचनम् इति कथयति।
अस्तु पश्यामः। तत्र नक्षत्रे यदि अभिधीयेते इत्यर्थः, सूत्रार्थः तु द्रष्टव्यः वर्तते। प्रकृते सूत्रार्थः उक्तः द्वित्वे बहुत्वप्रयुक्तं कार्यं वा स्यात्। शेषपूर्णेन एव प्रकृते सूत्रार्थः क्रियमाणः अस्ति इति भाति। नक्षत्रे इति प्रथमाद्विवचनं, नाम नक्षत्रं नक्षत्रे नक्षत्राणि इति कथ्यते। प्रथमाद्विवचनं वर्तते नक्षत्रे। नक्षत्रे यदि अभिधीयेते के फल्गुनी प्रोष्ठ पदे इति वा पश्यामः। अग्रे कथयति चेन द्वयोः इत्यनुकर्षः। चेन नाम चकारेण, चकारः यः वर्तते प्रकृतसूत्रे यः च इति पठितः, तस्मात् द्वयोः इत्यस्य अनुवर्तनं प्रकृते भवति इत्यर्थः। एवं खलु? तदाह द्वित्वे इति सूत्रार्थः उक्तः। किं द्वित्वे बहुत्वप्रयुक्तकार्यं वा स्यात्, नाम द्वित्वे विवक्षिते बहुत्वप्रयुक्तकार्यं भवति इत्यर्थः। एवं खलु? नाम फल्गुन्योः द्वयोः प्रोष्ठपदयोश्च द्वयोः नक्षत्रयोः, नाम द्वयोः नक्षत्रयोः, एतत् नाम फल्गुन्यौ इति नक्षत्रद्वयस्य कृते कश्चन व्यवहारः क्रियते। नक्षत्रद्वयम् अस्ति, तयोः उभयोः नाम फल्गुन्यौ इति। तत्र एकः नक्षत्रः तस्य फल्गुनी इति नाम, अपरः एकं नक्षत्रं तस्य फल्गुनी इति नाम, अपरं नक्षत्रं तस्यापि फल्गुनी इति नाम। अतः फल्गुन्यौ इति व्यवहारः नक्षत्रद्वयाय। एवमेव प्रोष्ठपदे अपि द्वे, एकं नक्षत्रं प्रोष्ठपदा, अपरं नक्षत्रं प्रोष्ठपदा इति स्त्रियां नाम भवति। अतः द्वयोः नक्षत्रयोः कृते तत्र युगपद्व्यवहारः क्रियते प्रोष्ठपदे इति। तर्हि सूत्रार्थः इत्थं सरलतया ज्ञातव्यः। फल्गुन्योः द्वयोः प्रोष्ठपदयोश्च द्वयोः नक्षत्रयोः बहुवचनं विकल्पेन भवति इति। फल्गुन्यौ द्वे नक्षत्रे, व्याख्यायां नास्ति, मया स्पष्टतार्थमिदमुच्यमानं वर्तते ग्रन्थान्तरेण। फल्गुन्यौ द्वे नक्षत्रे, प्रोष्ठपदे अपि द्वे एव भवतः। यथा फल्गुन्यौ द्वे नक्षत्रे भवतः तद्वदेव प्रोष्ठपदे अपि द्वे नक्षत्रे भवतः। तेन द्वयोः द्विर्वचनं प्राप्तम्। बहुवचनम् अन्यतरस्यां विधीयते। बहुवचनत्वविधानं विकल्पेन एतेन सूत्रेण क्रियते इत्यर्थः। समीचीनम्। तत्र उदाह्रियते किं? पूर्वे फल्गुन्यौ पूर्वाः फल्गुन्यः इति। पश्यन्तु, यद्यपि नक्षत्रद्वयमेव, द्वयोः नक्षत्रयोः कृते फल्गुन्यौ इति व्यवहारः, परन्तु तयोः द्वयोः कृते बहुत्वस्य प्रयोगः कर्तुं शक्यते इति। तत्र पूर्वे फल्गुन्यौ इति, पूर्वा, पूर्वेः, पूर्वाः इति द्विवचने अयं प्रयोगः अस्ति। पूर्वे फल्गुन्यौ, तत्र द्विवचने बहुत्वप्रयुक्तं कार्यं भवति। नाम अत्र बहुवचनस्यापि, द्वयोः कृते एव बहुवचनस्यापि प्रयोगः कर्तुं शक्यते। अर्थात् पूर्वाः फल्गुन्यः, एवं रीत्या तत्र बहुत्वे अपि प्रयोगः कर्तुं शक्यते। साक्षात् तथैव यथा अस्मदो द्वयोश्च इत्यत्र द्वित्वे विवक्षिते बहुवचनं वयं कुर्मः तद्वत्। अतः एवं रीत्या बहुत्वयुक्तः प्रयोगः अपि अत्र अवगन्तव्यः। विकल्पेन भवति इति कृत्वा पक्षे एकवचनत्वं द्विवचनत्वं यथावत् तिष्ठति। पूर्वे फल्गुन्यौ इति। एवमेव पूर्वे प्रोष्ठपदे, पूर्वाः प्रोष्ठपदाः। किमर्थं पूर्वे इति तत्र विशेषणं दीयते? अर्थात् तत्र
पूर्व फाल्गुनी उत्तरा फाल्गुनी एवं रीत्या पूर्व प्रोष्ठपद उत्तर प्रोष्ठपद एवं रीत्या नक्षत्रेषु अपि कश्चन व्यवहारः वर्तते। अतः एते फल्गुन्यौ पूर्वे फल्गुन्यौ एव स्तः न तु उत्तरे फल्गुन्यौ स्तः। अतः तत्र एतादृशविशेषणं तद् एतैः नक्षत्रैः सह योज्यते। विशेषेण तु ज्योतिषशास्त्रे अनयोः नक्षत्रयोः पृष्ठभूमिः ज्ञातुं शक्यते। एवं पूर्वाः फाल्गुन्यः क्षन्तव्य प्रोष्ठपदा इति विषये पूर्वे प्रोष्ठपदे पूर्वाः प्रोष्ठपदाः इति एवं रीत्या प्रयोगः भवति। पूर्वे प्रोष्ठपदे इत्यस्ति खलु, तत्र स्वाभाव्येन द्वित्वमेव भवति। कुतः? यथा द्वयोः नक्षत्रयोः इदन्नाम, तत्र द्वित्वे विवक्षिते बहुत्वस्यापि प्रयोगः भवितुम् अर्हति। पूर्वाः प्रोष्ठपदाः इत्येवं रीत्या। किं कथयति अग्रे? पूर्वे प्रोष्ठपदे इति व्याख्याता कथयन् अस्ति। स्त्रीत्वात् औंशीभावः, नाम स्त्रीत्वात् स्त्रीत्वं भवति औङशीभावः। औ इति प्रत्ययः आयाति, तस्य स्थाने शी इति भवति। प्रोष्ठपदाशी प्रोष्ठपदाई प्रोष्ठपदे इति प्रयोगः भवति इत्यर्थः। अग्रे कथयति प्रोष्ठपदा भाद्रपदा स्त्रियाम् इत्यमरः। प्रोष्ठपदा च भाद्रपदा इति स्त्रीलिङ्गे भवति इति अमरकोशे उक्तम् अस्ति। फल्गुनी इत्यपि स्त्रीलिङ्गे एव भवति। फल्गुनी इति शब्दविषये अपि कथनीयं व्याख्यात्रा। साक्षात् प्रोष्ठपदा इत्यस्मिन् विषये एव कथयन् अस्ति। अस्तु, फल्गुनी शब्दविषये तेन तादृशः कश्चन विशेषः न लक्षितः स्यात् इति कृत्वा न उच्यमानं वर्तते। प्रोष्ठपदा इत्यत्र तु अमरप्रामाण्यपूर्वकं कथयन् अस्ति। भवतु। व्याख्याता अपि स्वग्रन्थरचनायां स्वतन्त्रः। अस्तु, इदानीम् अग्रे अत्र प्रत्युदाहरणविचारः वर्तते। पश्यन्तु, एतावता द्वित्वे विवक्षिते अथवा द्वित्वे बहुत्वकार्यं यदस्माभिः कृतम् एतेन सूत्रेण, तत्कार्यं तादृशफल्गुनी शब्दस्य एव भवति यत् फल्गुनी शब्दः नक्षत्रवाचकः भवति। एवमेव तादृश प्रोष्ठपदा शब्दस्य एव तत्र बहुत्वकार्यं भवति द्वित्वस्य, नाम बहुवचनत्वं भवति द्विवचनस्थस्य, यः प्रोष्ठपदा शब्दः नक्षत्रवाचकः अस्ति। यत्र तु एषः फल्गुनी इति शब्दः नक्षत्रवाचकः नास्ति, अपि च एषः प्रोष्ठपदा इति शब्दः नक्षत्रवाचकः नास्ति, तत्र तु बहुवचनत्वं न भवति, अपि तु द्विवचनत्वम् एव तिष्ठति खलु। तर्हि किं तादृशः अपि शब्दः फल्गुनी इति अस्ति वा यः नक्षत्रवाचकः न भवति? अस्ति चेत् कथम्, अथवा तस्य कः अर्थः इति जिज्ञासा जायते। एवमेव तादृशः प्रोष्ठपदा इति शब्दः अस्ति वा यः तत्र नक्षत्रवाचकः नास्ति, भिन्नार्थे अस्ति। भिन्नार्थे अस्ति चेत् कः सः अर्थः इत्यपि जिज्ञासा जायते। अतः वयम् इदानीं द्रक्ष्यामः यत् फल्गुनी इत्यादयः शब्दाः, प्रकृते तु एकः एव शब्दः स्वीकृतः, एवं प्रोष्ठपदा इति नक्षत्रविषये अपि चिन्तयितुं शक्येत। तर्हि तत्र फल्गुनी शब्दः अर्थान्तरे अपि भवति। अर्थान्तरं कथं गृह्णाति तद्द्रष्टव्यम्। अतः तदर्थं प्रत्युदाहरणं यद्दत्तं, किं फल्गुन्यौ माणविके इति उदाहरणान्तरं यद्दत्तं वर्तते, तस्य उदाहरणान्तरस्य सिद्धिः किञ्चित् सामान्येन ज्ञातव्या।
माणविके अर्थात माणवकः इति उच्यते खलु अस्माभिः गुरुकुले वसतः ब्रह्मचारिणः कृते अथवा तत्र किशोरावस्थापन्नः कश्चन बटुः यः भवति तस्य कृते माणवक इति व्यवहारं कुर्मः तस्य स्त्रीलिङ्गे माणविके इत्युच्यते एवं खलु किशोरावस्थायां काचित् चिरण्टी वा बालिका वा इति वक्तुं शक्यते अस्तु अथवा गुरुकुले अधीयाना काचित् बालिका इति वक्तुं शक्यते तत्र कथयति फल्गुनी नक्षत्रयुक्तकाले जाते इत्यर्थः तत्र माणविके इत्यनयोः माणविका माणविके माणविकाः तत्र द्विवचने प्रयुक्तं प्रत्युदाहरणे माणविके तत् माणविके इति शब्दस्य विशेषणं भवति किं फल्गुन्यौ परन्तु तस्य अर्थः फल्गुनी नक्षत्रे इति न भिन्नः एव अर्थः कः फल्गुनी नक्षत्रयुक्त काले जाते नाम फल्गुनी नाम इमे माणविके यस्मिन् समये फल्गुनी नक्षत्रम् आसीत् तन्नक्षत्र समये नाम यः कालः फल्गुनी नक्षत्रस्य आसीत् तन्नक्षत्र समये इमे माणविके जाते उत्पन्ने अतः कृत्वा इमे फल्गुन्यौ स्तः इमे माणविके तर्हि तत्र फल्गुन्यौ इति शब्दः नक्षत्रवाचकः नास्ति अपितु तन्नक्षत्रयुक्तकाले ये जाते माणविके तयोः विशेषणम् अस्ति फल्गुन्यौ इति पदम् एवं किल कथमयमर्थः लभ्यते चेत् तत् प्रक्रियां दर्शयति नक्षत्रेण युक्तः कालः इत्यण फल्गुनी इति शब्दात् अण प्रत्ययः क्रियते फल्गुनी अण नक्षत्रेण युक्ते काले जाते इत्यस्मिन् अर्थे अण प्रत्ययः क्रियते का स्थितिः फल्गुनी अण लुबविशेषे इति लुपु इत्यनेन तस्य लोपः भवति फल्गुनी इत्येव अवशिष्यते ततः जातार्थे आदौ तु नक्षत्रेण युक्तः कालः इत्यनेन अण एव भवति आदौ अतः नक्षत्रेण युक्तः कालः अपि फल्गुनी इत्येव भवति तत्र अणः लुक् कृतः ततः जातार्थे नाम तस्मिन् काले जातार्थे इत्यस्मिन् जातार्थे नाम जाते इत्यस्मिन् अर्थे फल्गुन्यषाढाभ्यां टानौ वक्तव्यौ इति वार्तिकेन ट प्रत्ययः भवति इदं वार्तिकम् अग्रे पठिष्यते तद्धितेषु तर्हि का स्थितिः भवति फल्गुनी ट इत्यस्य अ अवशिष्यते फल्गुनी तत्र फल्गुनी इत्यत्र ईकारलोपः भवति यस्येति च फल्गुन मेलनेन फल्गुन इति आयाति ततः परं फल्गुन इति शब्दः टिदन्तः अकारान्तश्च अतः टिड्ढाण द्वयसजदग्नै इत्यादिना सूत्रेण टित्वात् ङीष् प्रत्ययः भवति फल्गुन ई पुनः भत्वात् अकारलोपः फल्गुन ई फल्गुनी इति सिद्ध्यति तस्य अधुना एवं रीत्या सर्वामपि प्रक्रियां दृष्ट्वा अस्माभिः ज्ञातम् अयं शब्दः फल्गुनी शब्दः यः वर्तते तस्य कः अर्थः नाम फल्गुनी नक्षत्रकाले जाता या सा फल्गुनी इति अतः सः अत्र द्विवचनत्वेन उपयुज्यते फल्गुन्यौ माणविके एकवचने अपि भवितुमर्हति यदा नक्षत्रार्थः नास्ति तदा एकवचनमपि भवितुमर्हति एषा माणविका फल्गुनी अस्ति इत्यर्थः कश्चन पुमान् चेत् एषः माणवकः फल्गुनः अस्ति इत्यर्थः बहुवचने अपि भवितुम् अर्हति बहुवचने भवितुमर्हति वा न नक्षत्रार्थे गम्यमाने एव तत्र बहुत्वं विकल्पेन इति नक्षत्रार्थ भिन्ने अर्थे तु बहुत्वं न नाम
द्वित्वे बहुत्व प्रयुक्तं कार्यं न भवितुम् अर्हति। तदेव सूक्ष्मया बुद्धया अत्र समन्वयनं कर्तव्यं। नाम द्वित्वे प्रयोक्तव्ये बहुत्वकार्यं नाम द्वयोः कृते बहुवचनत्वं न वक्तुं शक्नुमः। फल्गुन्यौ माणविके इमे स्तः इति कृत्वा तयोः द्वयोः कृते एव यथा नक्षत्रयोः कृते अस्माभिः बहुवचनं प्रयुक्तं फल्गुन्यः प्रोष्ठपदाः द्वयोः नक्षत्रयोः कृते एव। तद्वत् द्वयोः फल्गुन्योः माणविकयोः कृते बहुत्वप्रयोगः न कर्तुं शक्यते। फल्गुन्याः माणविकाः इति वक्तुं न शक्यते। परन्तु यत्र बहुसंख्याकाः माणविकाः सन्ति नाम द्वे न स्तः तिस्रः सन्ति अथवा ततोपि अधिकाः सन्ति तासां अपि च फल्गुनी नक्षत्रे ताः जाताः तदा तु बहुत्वं प्रयोक्तुं शक्यते। कुतः? यथा तत्र बहुत्वमेव अस्ति, द्वित्वं नास्ति। द्वयोः कृते बहुत्वप्रयोगः न सम्भवति इति। एवं रीत्या प्रत्युदाहरणे समन्वयनं कर्तव्यम्। एवञ्च फल्गुन्यौ माणविके इति प्रत्युदाहरणम् अपि दृष्टम्। अत्रापि द्वित्वे विवक्षिते बहुत्वकार्यं बहुवचनं यथा न स्यात् तदर्थं सूत्रे नक्षत्रे इति ग्रहणं कृतम् अस्ति इत्यर्थः। नक्षत्रे इति ग्रहणवशात् तु नक्षत्रार्थे एव द्वित्वे विवक्षिते बहुवचनत्वं न तु नक्षत्रार्थ भिन्नार्थे द्वित्वे विवक्षिते बहुवचनत्वम् इत्यर्थः। एवं खलु स्पष्टं चेत् अग्रे गच्छामः। प्रत्यक्षश्रोता यः कोऽपि नास्ति यद्यपि तथापि यदि कोऽपि शृण्वन् स्यात् तर्हि अग्रे गच्छामः इत्यर्थः भवतु। अग्रे सूत्रम् अस्ति। एतावता सूत्रत्रयम् अस्माभिः बहुवचनविधायकं सूत्रं पठितं। नाम एकत्वस्य बहुवचनत्वम् अपि च एकत्वस्य द्वित्वस्य च बहुवचनत्वं द्वित्वस्य च बहुवचनत्वकार्यार्थं सूत्रत्रयम् अस्माभिः पठितम्। इदानीं वयं बहुवचनस्य द्विवचनविधानं पठिष्यामः। तादृशी एषा संस्कृतभाषा। विशिष्टाः सन्ति अत्र प्रयोगाः ये च सम्यक्तया अन्वाख्याय अस्माभिः महर्षिभिः संरक्ष्य स्थापिताः सन्ति। अस्तु, सूत्रं वर्तते तिष्य पुनर्वस्वोर्नक्षत्रद्वन्द्वे बहुवचन। पुनः पठामि, क्षन्तव्यः, विच्छेदः जातः। तिष्य पुनर्वस्वोर्नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यम् इति पदच्छेदं पश्यामः। तिष्य पुनर्वस्वोः षष्ठी विभक्तेः द्विवचनं भवति। तिष्य पुनर्वसू इति ऊकारान्तस्य शब्दस्य नक्षत्रद्वन्द्वे सप्तमी विभक्तेः एकवचनं बहुवचनस्य षष्ठ्यन्तं पदम् एकवचनान्तं द्विवचनम् इति प्रथमान्तं विधीयमानं नित्यम् इत्यपि प्रथमान्तं विधीयमानम् आहत्य पञ्चपदात्मकं सूत्रं भवति। एवं किल? तत्र कश्चन विग्रहः व्याख्यात्रा अपि उच्यमानः वर्तते। किं? तिष्यश्च पुनर्वसूच इति विग्रहः कस्य? तिष्य पुनर्वस्वोः इत्यत्र। तिष्यश्च पुनर्वसूच तिष्य पुनर्वसू तयोः तिष्य पुनर्वस्वोः इति। अग्रे कथयति तिष्य शब्दात् पुनर्वसु शब्दात् च नक्षत्रेण युक्तः कालः इति अण प्रत्ययः भवति। लुबविशेषे लोपः भवति। ततः जातार्थे सन्धिवेलाद्यण
श्रविष्ठा फल्गुनी प्रोष्ठपदानांच नक्षत्रे इत्यायना लुक् जात्याख्यायामेकस्मिन् अग्रे तु भिन्नः विचारः परन्तु तिष्य पुनर्वसवः ओहो हो अहं तु अग्रे गतः क्षन्तव्यः व्याख्यात्रा तु तावत् ततः प्राक्तनपङ्क्तिः त्यक्ता पुनः तत्र आगच्छामि किं पूर्वं तु किं साक्षात् उदाहरणे एव प्रविष्टं मया चिन्तितं मया प्राक्तनपङ्क्तिम् अदृष्ट्वा अग्रेव व्याख्यानम् आरब्धं क्षन्तव्यः प्रत्यागच्छन्तु तिष्य पुनर्वस्वोः आदौ उदाहरणं ददाति विशाखानुराधाः इति तदनन्तरं तस्य विग्रहं प्रदर्शयति भवतु अतः वयम् आदौ तस्य उदाहरणमेव पश्यामः एवं तर्हि उदाहरणम् आदौ द्रष्टव्यम् सूत्रस्य अर्थः कः कथयति बहुत्वं द्वित्ववत् भवति पूर्वम् अस्माभिः एकत्वस्य बहुत्वं कृतं द्वित्वस्य बहुत्वं कृतम् इदानीं बहुत्वस्य द्वित्वमपि भवति अस्माकं संस्कृतभाषायां केचन तादृशाः विशिष्टाः सन्ति तत्र प्रयोगाः कथं तद् उदाहरणं दृष्ट्वा ज्ञास्यते उदाहृतं किम् तत्र तिष्यश्च पुनर्वसूच तिष्य पुनर्वसू तिष्य पुनर्वसु तत्र स्तः द्वौ स्तः तत्र तिष्यश्च पुनर्वसूच तत्र तिष्य तत्र द्विवचनत्वं विहितं पश्यन्तु तिष्यः एकः अस्ति पुनर्वसु द्वौ स्तः अतः आहत्य त्रयः खलु सञ्जाताः एते आहत्य त्रय तिष्यः एकः पुनर्वसु द्वौ तर्हि एतेषां यदा द्वन्द्वं कुर्मः तदा द्वन्द्वे सति बहुत्वं खलु प्राप्यते इतरेतरयोगद्वन्द्वं यदा कुर्मः अतः तिष्य पुनर्वसवः इति खलु वक्तव्यम् परन्तु तथा न तत्र बहुत्वं यत् प्राप्तं भवति तस्य बहुत्वस्य द्विवचनम् एतेन सूत्रेण क्रियते पुनर्वसुश्च पुनर्वसु इति द्वित्वम् अस्ति तत्र तिष्यः एकः पुनर्वसु द्वौ अतः तिष्य पुनर्वसवः इति न भवति अपितु द्वित्वमेव भवति बहुवचनस्य द्वित्वमेव प्रकृते भवति तिष्य पुनर्वसु इत्येव व्यवह्रियते एवं खलु तत्र अत्रापि व्याख्यात्रा साक्षात् प्रत्युदाहरणस्य विचारः कृतः अस्ति उदाहरणस्य विचारः न कृतः अस्ति तत्र विशेषः नास्ति इति कृत्वा न कृतं स्यात् अपि च इदमपि तत्र बुद्धौ स्थापनीयं किम् इदं विधानं नक्षत्रद्वन्द्वे सत्येव नक्षत्रस्य द्वन्द्वः यदा क्रियते नक्षत्रस्य द्वन्द्वसमासः यदा विवक्षितः भवति नक्षत्रस्य द्वन्द्वत्वं यदा करणीयं भवति तदा एव नक्षत्रभिन्नस्य द्वन्द्वस्य नायं प्रसङ्गः इत्यपि बुद्धौ स्थापनीयम् एवं खलु तिष्येति नक्षत्रविशेषः पुनर्वसु इत्यपि द्वयोः नक्षत्रयोः प्रसिद्धयोः नामविशेषः द्वित्वेन एव तत्र व्यवह्रियते एवं खलु आम् इदानीं तत्र कथयति किम् तिष्येति किम् नाम तिष्य पुनर्वस्वोः नक्षत्रद्वन्द्वे इति किम् इति किमर्थम् इत्यर्थः तिष्येति इति इत्यादिना तत्र तिष्य पुनर्वस्वोः तत्र यदि सूत्रे नोपात्तम् इति सूत्रे यदि तस्य ग्रहणं न क्रियते तर्हि का आपत्तिः स्यात् इत्यर्थः इति प्रश्नः क्रियते नाम प्रत्युदाहरणं खलु व्याख्यातव्यं वर्तते नाम तिष्य पुनर्वस्वोः विषये एव इदं वर्तते
नक्षत्रस्य प्रत्युदाहरणं तु पश्चात् पश्यामः। नाम नक्षत्रे नाम सूत्रे यदि नक्षत्रद्वन्द्वे इति नोच्येत तर्हि किं नक्षत्रम् इति न उच्येत। अग्रे तत्र तिष्येति नाम तिष्यपुनर्वसोः इति यदि नास्ति तर्हि तिष्यपुनर्वसु भिन्ननक्षत्राणि यानि वर्तन्ते तेषामपि द्विवचनत्वं प्राप्नुयात्। तत्र उदाहरणं दीयते, प्रत्युदाह्रियते किं विशाखानुराधाः। तत्र एवं विग्रहः इतः आरभ्य व्याख्यात्र चिन्तनं क्रियमाणमस्ति। किं विशाखे च अनुराधाश्च, विशाखे द्वे स्तः, अनुराधाश्च अनुराधा नक्षत्राणि बहूनि सन्ति। द्वे विशाखा नक्षत्रे स्तः, बहूनि अनुराधा नक्षत्राणि वर्तन्ते। अतः तत्र यदि सूत्रे तिष्यपुनर्वस्वोः इति नोच्येत, साक्षात् किमुच्येत, नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यम् इत्येतावदेव सूत्रं यदि क्रियेत तर्हि तिष्यपुनर्वस्वोः अपेक्षया अन्यानि यानि नक्षत्राणि सन्ति, यथा विशाखा नक्षत्राणि अनुराधा नक्षत्राणि च, विशाखा नक्षत्रे अनुराधा नक्षत्राणि च, तयोः द्वन्द्वे कर्तव्ये सत्यपि द्विवचनत्वं स्यात्। तत्तु नापेक्षितम्। विशाखे च अनुराधाश्च इति अनयोः द्वित्वप्रयुक्तं कार्यं वयं न कर्तुं शक्नुमः। विशाखानुराधे इति वक्तुं न शक्नुमः, अनिष्टः सः प्रयोगः। विशाखे च अनुराधाश्च इति विशाखानुराधाः इत्येव वक्तव्यं, बहुवचनत्वेन एव तत्र वक्तव्यं। तत्र बहुवचनत्वस्य द्विवचनत्वं न भवति, द्वित्वं न भवति एतेन सूत्रेण। कुतः तिष्यपुनर्वस्वोः इति ग्रहणसामर्थ्यात्, नक्षत्रविशेषाणां तत्र ग्रहणसामर्थ्यात् अन्येषां नक्षत्राणां द्विवचनत्वं न भवति इत्यर्थः। अतः प्रथमं प्रत्युदाहरणम् इदम् उक्तम्। इदानीम् अग्रे कथयति किम् नक्षत्रेति किम्, नाम नक्षत्रम् इति नोच्येत, केवलम् एवमेव उच्येत। किम् तिष्यपुनर्वस्वोर्द्वन्द्वे बहुवचनस्य द्विवचनं नित्यम्, यदि एतावदेव उच्येत तर्हि यत्र तिष्य इति अपि च पुनर्वसु इति नक्षत्रवाचकतान्न भजते तत्रापि द्विवचनविधानं भविष्यति। अत्रापि तादृशः एव विचारः, यादृशः विचारः गतसूत्रस्य प्रत्युदाहरणे फल्गुन्यौ माणविके इत्यत्र कृतः। तर्हि पश्यामः, तिष्य शब्दः किम् नक्षत्रभिन्नवाचकः अपि भवति, अथवा पुनर्वसु इति शब्दः किम् नक्षत्रभिन्नवाचकः अपि भवति। अतः तद् आदौ द्रष्टव्यम्। तत्र कथयति व्याख्याता किम् तिष्य पुनर्वसु इति। तिष्यश्च तत्र लेखनदोषवशात् विष्यश्च इति जातम् अस्ति, रामलाल कपूर ट्रस्ट प्रकाशने। तत्र तिष्यश्च इति कर्तव्यम्। तिष्यश्च पुनर्वसु च इति विग्रहः। तत्र तिष्यशब्दात् पुनर्वसु शब्दात् च नक्षत्रेण युक्तः कालः इत्यस्मिन् अर्थे अण्, तिष्यशब्दात् अण्, पुनर्वसु शब्दात् अण्, लुबविशेषे तेन लोपः। तदनन्तरं ततः जातार्थे सन्धिवेलात् यण्, सन्धिवेलात् अण्, सन्धिवेलात् दिषुतु नक्षत्रेभ्योऽण् इति एकं सूत्रं तद्धितेषु पठिष्यते। तेन सूत्रेण अण् प्रत्ययः जातार्थे। तस्यापि अणः शविष्ठा फल्गुनी इत्यादिना सूत्रेण लुक् भवति। शविष्ठा फल्गुन्यनुराधा स्वाति तिष्य पुनर्वस्वोर्नक्षत्राणि एवं किमपि एकं सूत्रम् अस्ति, अग्रे पठिष्यते तद्धितेषु। तेन तस्यापि लुक् जातार्थे विधीयमानस्य, नाम नक्षत्रकाले जातः इत्यस्मिन् अर्थे विहितः यः अण् तस्यापि लुक्। तर्हि अन्ततो गत्वा किम् अवशिष्टम्? तिष्य इत्येव अवशिष्टम्।
पुनर्वसु इत्येव अवशिष्टम्। परन्तु अर्थभेदः अस्ति। अत्र तिष्य इत्यस्य अर्थः नाम तिष्य नक्षत्रे यः जातः सः। पुनर्वसु इत्यस्य अर्थः नाम पुनर्वसु इत्यस्मिन् नक्षत्रे यौ जातौ तौ। तर्हि प्रकृते तिष्य अपि च पुनर्वसु इति द्वौ शब्दौ नक्षत्रवाचकौ न स्तः। इदानीम् आगच्छन्तु प्रत्युदाहरणविचारे। यदि सूत्रे नक्षत्रग्रहणं नास्ति तर्हि नक्षत्रवाचकत्वं यत्र तिष्य पुनर्वसु इत्यनयोः शब्दयोः नास्ति, यथा अस्माभिः अधुना प्रतिपादितं, तत्रापि बहुत्वस्य द्विर्वचनं भविष्यति। तथा चेत् तिष्य पुनर्वसवः माणवकाः इति प्रयोगः न भविष्यति। तिष्य पुनर्वसू माणवकौ इति बहुवचनस्य द्विवचनत्वं सिद्धं भविष्यति। तत्तु नापेक्षितं। बहवः माणवकाः सन्ति, ते माणवकाः तिष्य पुनर्वसवः सन्ति, नाम तिष्य नक्षत्रे पुनर्वसु नक्षत्रे च जनिं प्राप्तवन्तः। अतः ते तिष्य पुनर्वसवः सन्ति। तर्हि ते तु बहवः सन्ति, तान् बहून् वयं द्वित्वेन व्यवहर्तुं न शक्नुमः। कुतः? यतः तत्र तिष्य पुनर्वसु इति शब्दः यः प्रयुज्यमानः वर्तते, यस्य च विग्रहः तिष्यश्च पुनर्वसु च एवं रीत्या कृतः, तत्र तिष्य शब्दः न नक्षत्रवाचकः, अपि तु तिष्य नक्षत्रे यः जातः तद्वाचकः। अपि च पुनर्वसु इति शब्दः न नक्षत्रवाचकः, अपि तु पुनर्वसु इत्यस्मिन् इति नक्षत्रकाले यः जातः तद्वाचकः। अतः तिष्य पुनर्वसवः माणवकाः इत्येव उच्यते, न तु तिष्य पुनर्वसू माणवकौ इति बहुनां कृते तथा न उच्यते। एवं किल? एवं तर्हि प्रत्युदाहरणविचारं पुरस्कृत्य व्याख्यात्रा उक्तम्। एतावान् विचारः अस्मिन् सूत्रे आसीत्। अग्रे कथयन्नस्ति किं जात्याख्यायाम् इत्यादि चतुस्सूत्र्याः अत्र सङ्गतिः चिन्त्या। तदेव तत्त्वबोधिनीकारेण अपि इदमुक्तम् आसीत् खलु। गतपाठे मया ततः एव आरम्भः कृतः आसीत्। किं नाम अर्धर्चाः पुंसि च तत्त्वबोधिन्यां द्रष्टुं शक्नुवन्ति। अर्धर्चाः पुंसि च सनपुंसकम् इत्यनयोर्मध्ये जात्याख्यायाम् एकस्मिन् बहुवचनमन्यत्र इति इत्यादि चतुस्सूत्र्याः सङ्गतिः चिन्त्या। नाम सम्बन्धः नास्ति। या धारा प्रचलन्ती अस्ति, समासप्रकरणम् अस्ति भोः, तत्रापि तत्पुरुषसमासप्रकरणे तत्पुरुषान्तानां तत्र लिङ्गनिर्धारणं क्रियमाणम् अस्ति। केन? अर्धर्चाः पुंसि च इत्यनेन, सनपुंसकम् इत्यनेन चापि। तत्र मध्ये आगत्य नाम लिङ्गनिर्णये प्रकृते वचननिर्णयः कुतः आरब्धः? अतः किञ्चित् धारातः भिन्नम् एव मध्ये उपात्तं वर्तते इति भाति। अतः एतत् सूत्रचतुष्टयस्य अत्र सङ्गतिः चिन्तनीया एव इति कथयन्तः सन्ति व्याख्यातारः। मया तु कथञ्चित् ह्यः गतपाठे अपि उक्तं, नाम तदेव कथञ्चित् अवशिष्टानि इमानि सूत्राणि बहुवचनविधायकानि अपि च द्विवचनविधायकानि अन्यत्र प्रकरणेषु एतत् चतुस्सूत्र्यै उपयुक्तं स्थानं न दृष्टम्। अतः अस्तु, कथञ्चित् इदानीं मया मम कौमुदी तु तादृशी निर्मातव्या वर्तते यस्याम् एकमपि सूत्रं च्युतं न भवेत्। सर्वाणि अपि पाणिन्युक्तसूत्राणि तत्र निश्चयेन उपन्यस्तानि भवेयुः। अतः कथञ्चित् अस्तु अत्र मध्ये स्थापयामि एतानि 4 सूत्राणि इति कृत्वा स्थापितवान् स्यात् इति। यद्यपि प्रकृते किञ्चित् विग्रहादिषु वयं समासं कृतवन्तः, द्वन्द्वसमासं वा अथवा अन्यविधं समासं वा, परन्तु प्रधाना चर्चा तु प्रकृते वचनस्य वर्तते, वचनविपरिणामस्य वर्तते, वचनविधानस्य वर्तते, न तु लिङ्गविधानस्य न च समासविधानस्य। लिङ्गविधानं तत्र समासवशात् क्रियमाणम् अस्ति अस्माभिः, नपुंसकलिङ्गविधानम् अथवा पुंलिङ्गविधानं तत्पुरुषस्य।
परन्तु मध्ये वचनविधानं तत्र चिन्तनीयम् इति अथवा न युक्तं प्रकृते इति तत्र व्याख्यातॄणां किञ्चन वचनम् अत्र दृश्यमानं वर्तते। कदाचित् नागेशादिभिः अपि उक्तं स्यात् वा, तदर्थं सद्यः एकवारम् अहम् एतत् सूत्रगतं शेखरं पश्यन्नस्मि। तिष्य पुनर्वसु फल्गुन्यमाणविके कुतः आरब्धं जात्याख्यायाम् इत्यतः अर्धर्चाः पुंसि तत्र नागेशः कथितवान्, सः समर्थितवान् अस्ति इति भाति। किं कथयति? ननु लिङ्गप्रकरणं व्यर्थम् अर्धनावम् इत्याद्यर्थम् लोकाश्रयत्वाल्लिङ्गस्य इत्यस्य आवश्यकत्वादिति चेत् सत्यम्। जात्याख्यायाम् इत्यादि सूत्रसमूह वदिष्टापत्तेः। अग्रे कथयति तद्ध्वनयन् प्रकृत अनुपयुक्तान्यपि तानि व्याचष्टे। नागेशः समर्थितवान् वा इति भाति। किं कथयति? तस्य अभिप्रायः कः? किं कथयति? ननु लिङ्गप्रकरणं व्यर्थम्। नाम प्रकृतनपुंसकादिलिङ्गविधानम् अत्र अस्माभिः पठ्यमानं वर्तते। अर्धनावम् इत्याद्यर्थं लिङ्गस्येत्यस्य नाम लिङ्गस्य इत्यस्य आवश्यकत्वादि चेत् सत्यम्। नाम व्यर्थं नास्ति, तथापि लिङ्गप्रकरणम् अपेक्षितम् इति चेत् सत्यं। जात्याख्यायाम् इत्यादिसूत्रसमूहवदिष्टापत्तेः। तदेव, तथा प्रबला युक्तिः न भाति नागेशस्यापि। सः लिङ्गस्य किमपि नाम लिङ्गविधानस्य प्रकृते वैयर्थ्यम् इत्यादि उक्त्वा लोकाश्रयणात् लिङ्गविधानं ज्ञातुं शक्यते इति कृत्वा, तथापि लोकाद् आश्रितानि लिङ्गानि चेदपि तेषामपि अन्वाख्यानं कर्तव्यं खलु। अतः तस्य लिङ्गप्रकरणस्य आवश्यकत्वम् अस्ति चेत् सत्यं। तद् उक्त्वा तत्र कथयति जात्याख्यायाम् इत्यादि सूत्रसमूह वदिष्टापत्तेः। नाम जात्याख्यायाम् इति सूत्रसमूहस्य यथा अपेक्षा तद्वत् लिङ्गप्रकरणस्यापि अपेक्षा अस्ति इति नागेशस्य कश्चन अभिप्रायः मया किञ्चित् ज्ञायमानः वर्तते। साक्षात् एतेषां सूत्राणां प्रकृते संगतिः चिन्तनीया इति तु नोक्तवान् एषः, एवं खलु? अतः नोक्तवान् चेत् समीचीनमेव भवतु। वयम् एतावद् विचिन्त्य अग्रे गच्छन्तः स्मः। एतावान् विचारः पर्याप्तः एतत् सूत्रचतुष्टये। पुनः अर्धर्चाः पुंसि च इत्यादिभिः सूत्रैः पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः अपतन् तत्र पूर्ववदश्ववडवौ रात्रान्हाः पुंसि अपतन् नपुंसकम् अर्धर्चाः पुंसि इत्यादिभिः या लिङ्गचर्चा तत्पुरुषविषयिणीया क्रियमाणा आसीत्, तां चर्चामेव अनुसरन्तः वयम् अग्रे गच्छामः। तत्र सूत्रं भवति अग्रे स नपुंसकम् इति। पुनः द्वितीयाध्यायस्य चतुर्थे पादे अस्माकं प्रवेशः अस्ति। तत्र पदद्वयं सः अपि च नपुंसकं तच्छब्दस्य प्रथमाविभक्तेः एकवचने सः इति प्रयोगः भवति। नपुंसकम् इति विधीयमानं प्रथमान्तं वर्तते। एवं खलु? कथितं सूत्रं 17 सूत्रम्। अतः तत्रत्यानि अष्टाध्याय्याः सूत्राणि सूत्रक्रमः च बुद्धौ स्थापनीयः।
तर्हि किं कथयति ग्रन्थकारः व्याख्याता वा तद्द्रष्टव्यम्। द्विगुरेकवचनम् इति द्विगुः द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इति द्वन्द्वश्च तच्छब्देन परामृश्यते। एवं खलु? तच्छब्देन नाम सः इत्यत्र तच्छब्दः वर्तते खलु, तद् इति शब्दस्य प्रथमाविभक्तेः एकवचनं भवति, तद् सः इति। तेन नाम सः नाम कः इति चेत् द्विगुरेकवचनं, ततः द्विगुः आयाति खलु। अष्टाध्याय्याः क्रमानुसारम्। अपि च द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यतः द्वन्द्वः इति आयाति। अतः सः द्विगुः स च द्वन्द्वः। अपि च किं कथयति, तौ च समाहारार्थावेव विवक्षितौ। कुतः? व्याख्यानात्। तदाह समाहारे इति नाम यः द्विगुः अत्र आगच्छन्नस्ति, समाहारार्थः द्विगुः एव अत्र विवक्षितः। अपि च यः द्वन्द्वः आयाति सोऽपि अत्र समाहारद्वन्द्व एव विवक्षितः। कुतः? व्याख्यानसामर्थ्यात्। कुतः? यतः समाहारार्थेतरस्य तु पूर्वं व्यवस्थाः उक्ताः वर्तन्ते, अथवा अग्रे काचित् व्यवस्थाः वक्ष्यन्ते। अतः प्रकृते समाहारार्थौ एव इमौ अपेक्षितौ। कौ? द्विगुः द्वन्द्वश्च। अतः आह किमाह समाहारे, सूत्रार्थम्। समाहारे इति नाम समाहारे द्विगुः द्वन्द्वश्च नपुंसकं स्यात्। नाम समाहारे विद्यमानः द्विगुः, समाहारे च विद्यमानः यः द्वन्द्वः, नाम यत्र समाहारविवक्षा भवति यस्य द्विगोः यस्य च द्वन्द्वस्य, तादृशः द्विगुः तादृशश्च द्वन्द्वः नपुंसकलिङ्गे भवति इत्यर्थः। कथयति परवल्लिङ्गतापवादः। परवल्लिङ्गतायाः अयम् अपवादः अस्ति भोः इति। परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति प्रबाध्य इदं प्रवर्तते इत्यर्थः। किमुदाहरणम्? पञ्चगवम् इत्युदाहरणम्। पञ्चानां गवानां समाहारः पठितमस्ति। उदाहरणं पूर्वं तद्धितार्थोत्तरपदमाहारे च इत्यत्र खलु। तत्र पञ्च गो इति आयाति। अपि च तस्य गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः भवति। पञ्च नैव न पञ्च गो इत्यवस्थायां अत्र इदं भवति खलु, समासान्तः प्रत्ययः खलु भवेत्। पञ्चगवम् कः समासान्तः प्रत्ययः? केन च इति विचारणीयं खलु। गोरतद्धितलुकि तत्सूत्रं तावता न पठितम् अस्ति वा अस्माभिः? पठितं टच् विधायकं सूत्रं। गोरतद्धितलुकि पञ्चगवधनम् इति तु निर्मितं सत्यं, पञ्चगवमिति न निर्मितं वा? गोरतद्धितलुकि इति सूत्रं पठितमिति स्मरामि। तत्र पश्यन्तु, पञ्चानां गवां समाहारः संख्यापूर्वदिगु इत्यतः पूर्वमेव पठितं वर्तते। किं? गोरतद्धितलुकि इति। अपि च तद्धितार्थोत्तरपदसमाहारे च इत्यस्य एव तत्र उदाहरणत्वेन अग्रे तत्र टच् प्रत्ययः समासान्तः पठितः अस्ति अस्माभिः। अस्तु, तर्हि गोरतद्धितलुकि इत्यनेन समासान्तः टच् प्रत्ययः भवति। पञ्चगो अवादेशः, पञ्चगव पञ्चगव। प्रकृते समाहारः अस्ति, समाहारद्विगुः वर्तते इति कृत्वा स नपुंसकम् इत्यनेन सूत्रेण
नपुंसकत्वं भवति। अतः पञ्चगवम् इत्येव उपयुज्यते। अन्यथा परमलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन सूत्रेण शब्दस्य स्त्रीत्वमपि भवति पुल्लिङ्गत्वमपि भवति। स्त्रीत्वविवक्षा अस्ति चेत् स्त्रीत्वमेव स्यात्। पञ्चगवा इति भवति स्म। अथवा पुल्लिङ्गं चेत् पञ्च गवाः इति किमपि अनिष्टः प्रयोगः भवति स्म। अतः सनपुंसकम् इत्यनेन तत्र सनपुंसकम् इत्यनेन तत्र नपुंसकत्वमेव विधीयते। अपि च समाहारे तस्य एकवत्वं तु अस्माभिः पूर्वं पठितम्। एकवत्वं च भवति इत्यर्थः। अग्रिमम् उदाहरणं किं दीयते? इदमुदाहरणं तु समाहार द्वन्द्वस्य आसीत्। समाहार द्विगोः आसीत्। समाहार द्विगोः आसीत्। इदानीं समाहार द्वन्द्वस्य उदाहरणम् अग्रे अस्माभिः अवलोक्यते। दन्तोष्ठम् इति। दन्ताश्च ओष्ठौ च इति विग्रहः तत्र पठिष्यते सूत्रं द्वन्द्वप्रकरणे। द्वन्द्वश्च प्राणिपूर्यसेनाङ्गानाम् इत्यनेन सूत्रेण तत्र समाहारद्वन्द्वः क्रियते। समाहारे च एकत्वं भवति। अतः दन्तोष्ठम् इति। प्रकृते अपि तत्र पर्वलिङ्गता प्राप्ता, परन्तु एतेन नपुंसकत्वं प्रयुज्यते। ओष्ठशब्दः पुल्लिङ्गे खलु। ओष्ठः दन्ताश्च ओष्ठौ च अतएव उच्यते। दन्ताश्च ओष्ठौ च इति विग्रहः अतएव कृतः खलु, पुल्लिङ्गे अस्ति। अतः प्रकृतेपि ओष्ठशब्दस्य पुल्लिङ्गस्य समग्रस्य पुल्लिङ्गस्य लिङ्गं तदेव लिङ्गं समग्रस्य पदस्य प्राप्यमाणम् आसीत्। परन्तु सनपुंसकम् इत्यनेन समाहारद्वन्द्वत्वात् नपुंसकत्वविधानं कृतम्। अत्र वार्तिकम् अस्ति। अग्रे च वार्तिकस्य निषेधवार्तिकम् अस्ति। अन्यानि अपि कानिचन वार्तिकानि पठनीयानि सन्ति। तत्सर्वोऽपि विचारः अग्रिमे पाठे करिष्यते। अत्रैव मङ्गलं विधीयते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।